प्रियमित्राणि नमस्कारः। कलायाः भाषा संस्कृतं पठ्यताम् इत्यस्यां परियोजनायां भवतां हार्दं स्वागतम्। अद्य वयम् अस्याः परियोजनायाः अन्तर्गतस्य सङ्गीतशास्त्रस्य 28 श्लोकात् आरभ्य 33 श्लोकं यावत् पठिष्यामः। आदौ सन्दर्भं पठामः। ग्रन्थे आगतानां सप्तानाम् अध्यायानां वस्तुसङ्ग्रहः। श्लोकानां वाचनं कुर्मः। तत्र स्वरगताध्याये प्रथमे प्रतिपाद्यते शरीरं नादसम्भूतिः स्थानानि श्रुतयस्तथा ततः शुद्धाः स्वराः सप्त विकृतात्वादशाप्यमी कुलानि जातयो वर्णा द्वीपान्यार्षं च दैवतम् छन्दांसि विनियोगाश्च स्वराणां श्रुतिजातयः ग्रामाश्च मूर्छनास्तानाः शुद्धाः कूटाश्च सङ्ख्यया प्रस्तारः खण्डमेरुश्च नष्टोद्दिष्टप्रबोधकः स्वरसाधारणं जातिसाधारणमतः परम् काकल्यन्तरयोः सम्यक् प्रयोगो वर्णलक्षणं त्रिषष्टिरप्यलङ्कारास्त्रयोदशविधं ततः जातिलक्ष्मग्रहांशादि कपालानि च कम्बलम् नानाविधा गीतयश्चेत्येतावान् वस्तुसङ्ग्रहः। अधुना एतेषां श्लोकानां पदच्छेदं पठामः। तत्र स्वरगताध्याये प्रथमे प्रतिपाद्यते शरीरं नादसम्भूतिः स्थानानि श्रुतयः तथा ततः शुद्धाः स्वराः सप्त विकृताः 12 अपि अमी कुलानि जातयः वर्णाः द्वीपानि आर्षं च दैवतं छन्दांसि विनियोगाः च स्वराणां श्रुतिजातयः ग्रामाः च मूर्छनाः तानाः शुद्धाः कूटाः च संख्यया प्रस्तारः खण्डमेरुः च नष्टोद्दिष्टः प्रबोधकः स्वरसाधारणं जातिसाधारणम् अतः परम्
काकली अन्तरयोः सम्यक् प्रयोगः वर्णलक्षणं त्रिषष्टिः अपि अलङ्काराः त्रयोदशविधं ततः जातिलक्ष्म गृहांशादि कपालानि च कम्बलं नानाविधाः गीतयः च इति एतावान् वस्तुसङ्ग्रहः। अधुना एतेषां श्लोकानाम् अन्वयं पठामः। तत्र प्रथमे स्वरगताध्याये शरीरं नादसम्भूतिः तथा श्रुतयः स्थानानि ततः सप्त शुद्धाः स्वराः 12 अपि अमीविकृताः कुलानि जातयः वर्णाः द्वीपानि आर्षं दैवतं छन्दांसि स्वराणां विनियोगाः च श्रुतिजातयः ग्रामाः च मूर्छनाः तानाः शुद्धाः कूटाः च संख्यया प्रस्तारः। अतः परं खण्डमेरुः च नष्टोद्दिष्टः प्रबोधकः। स्वरसाधारणं जातिसाधारणं ततः काकल्यन्तरयोः सम्यक् प्रयोगः वर्णलक्षणं त्रिषष्टिः अपि अलङ्काराः ततः त्रिषष्टिः अपि त्रयोदशविधं जातिलक्ष्म गृहांशादि कपालानि च कम्बलं नानाविधाः गीतयः च इति एतावान् वस्तुसङ्ग्रहः प्रतिपाद्यते। अधुना व्याकरणात्मकं विवरणं पठामः। तत्र इति सप्तम्यर्थबोधकम् अव्ययम् तस्मिन् इति भावः। प्रथमे इति पदम् अकारान्तपुल्लिङ्गस्य प्रथम इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम् आदिमे इति भावः। स्वरगताध्याये इति पदम् अकारान्तपुल्लिङ्गस्य स्वरगताध्याय इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम् स्वरगतः इति अस्मिन् अध्याये इति भावः। शरीरम् इति पदम् अकारान्तनपुंसकलिङ्गस्य शरीर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। नादसम्भूतिः इति पदम् इकारान्तस्त्रीलिङ्गस्य नादसम्भूति इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। शब्दविभवः इति भावः। तथा इति अव्ययम्। श्रुतयः इति पदम् इकारान्तस्त्रीलिङ्गस्य श्रुति इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम्। षड्जाद्यारम्भिकाः इति भावः। स्थानानि इति पदम् अकारान्तनपुंसकलिङ्गस्य स्थान इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम्। स्थितयः इति भावः। ततः इति अव्ययम्। सप्त इति पदम् नकारान्तपुल्लिङ्गस्य सप्तन् इति शब्दस्य प्रथमा विभक्तेः बहुवचनान्तं रूपम्। शुद्धाः इति पदम् अकारान्तपुल्लिङ्गस्य शुद्ध इति शब्दस्य
प्रथमाविभक्तेः बहुवचनान्तं रूपम्। स्वराणां भेदः शुद्धाः इति भावः। स्वराः इति पदम् अकारान्तपुल्लिङ्गस्य स्वर इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। सरि ग इत्यादयः सप्तस्वराः इत्यर्थः। द्वादश इति पदं नकारान्तपुल्लिङ्गस्य द्वादशन् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। अपि इति अव्ययम्। समुच्चयः इति भावः। अमि इति पदं सकारान्तसर्वनामपुल्लिङ्गस्य अदस् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। एते इति भावः। विकृताः इति पदम् अकारान्तपुल्लिङ्गस्य विकृत इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। बीभत्साः इति भावः। कुलानि इति पदम् अकारान्तनपुंसकलिङ्गस्य कुल इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। वंशाः इति भावः। जातयः इति पदम् इकारान्तस्त्रीलिङ्गस्य जाति इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। स्वरजातयः इति भावः। वर्णाः इति पदम् अकारान्तपुल्लिङ्गस्य वर्ण इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। ध्वनिः अक्षरं वा इति भावः। द्वीपानि इति पदम् अकारान्तनपुंसकलिङ्गस्य द्वीप इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। पृथ्वी नक्षत्रम् इति भावः। आर्षम् इति पदम् अकारान्तनपुंसकलिङ्गस्य आर्ष इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। वैदिकम् इति भावः। दैवतम् इति पदम् अकारान्तनपुंसकलिङ्गस्य दैवत इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। देवसम्बन्धि इति भावः। छन्दांसि इति पदम् सकारान्तनपुंसकलिङ्गस्य छन्दस् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। वेदाः इति भावः। विनियोगाः इति पदम् अकारान्तपुल्लिङ्गस्य विनियोग इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। विनियोजनानि इति भावः। स्वराणाम् इति पदम् अकारान्तपुल्लिङ्गस्य स्वर इति शब्दस्य षष्ठीविभक्तेः बहुवचनान्तं रूपम्। सप्तस्वराणाम् इति भावः। श्रुतिजातयः इति पदम् इकारान्तस्त्रीलिङ्गस्य श्रुतिजाति इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। श्रुतिसम्बन्धिन्यः जातयः इति भावः। ग्रामाः इति पदम् अकारान्तपुल्लिङ्गस्य ग्राम इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। मूर्छनाप्रस्तारः इति भावः। मूर्छनाः इति पदम् आकारान्तस्त्रीलिङ्गस्य मूर्छना इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। गीताङ्गविशेषः ग्रामस्य सप्तमः भागः इति भावः। तानाः इति पदम् अकारान्तपुल्लिङ्गस्य तान् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। गानाङ्गविशेषः इति भावः। शुद्धाः
इति पदम् अकारान्तपुल्लिङ्गस्य शुद्ध इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। रागान्तरामिश्रितरागाः इति भावः। कूटाः इति पदम् अकारान्तपुल्लिङ्गस्य कूट इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। तानानां भेदाः इति भावः। सङ्ख्यया इति पदम् आकारान्तस्त्रीलिङ्गस्य सङ्ख्या इति शब्दस्य तृतीयाविभक्तेः एकवचनान्तं रूपम्। एकत्वाद्या सङ्ख्यया इति भावः। अतः इति अव्ययम्। अस्मात् इति भावः। परम् इति अव्ययम्। अनन्तरम् इति भावः। प्रस्तारः इति पदम् अकारान्तपुल्लिङ्गस्य प्रस्तार इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। छन्दः प्रभृतीनां प्रभेदज्ञापकसङ्केतविशेषः इति भावः। खण्डमेरुः इति पदम् उकारान्तपुल्लिङ्गस्य खण्डमेरु इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। नष्टोद्दिष्टयोः आधारितः इति भावः। नष्टोद्दिष्टः इति पदम् अकारान्तपुल्लिङ्गस्य नष्टोद्दिष्ट इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। एतौ खण्डमेरुसम्बद्धौ इति भावः। प्रबोधकः इति पदम् अकारान्तपुल्लिङ्गस्य प्रबोधक इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। प्रकर्षज्ञानी इति भावः। स्वरसाधारणम् इति पदम् अकारान्तनपुंसकलिङ्गस्य स्वरसाधारण इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। स्वरसामान्यम् इति भावः। जातिसाधारणम् इति पदम् अकारान्तनपुंसकलिङ्गस्य जातिसाधारण इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। जातिसामान्यम् इति भावः। काकल्यन्तरयोः इति पदम् अकारान्तपुल्लिङ्गस्य काकल्यन्तर इति शब्दस्य षष्ठीविभक्तेः द्विवचनान्तं रूपम्। काकलीनिषादान्तरगान्धारयोः इति भावः। सम्यक् इति अव्ययम्। प्रयोगः इति पदम् अकारान्तपुल्लिङ्गस्य प्रयोग इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। प्रयुक्तिः इति भावः। वर्णलक्षणम् इति पदम् अकारान्तनपुंसकलिङ्गस्य वर्णलक्षण इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। वर्णानाम् अलङ्काराणां व्याख्या इति भावः। त्रिषष्टिः इति पदम् इकारान्तस्त्रीलिङ्गस्य त्रिषष्टि इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। संख्याविशेषः इति भावः। अलङ्काराः इति पदम् अकारान्तपुल्लिङ्गस्य अलङ्कार इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। त्रयोदशविधम् इति पदम् अकारान्तनपुंसकलिङ्गस्य त्रयोदशविध इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। त्रयोदशप्रकाराः इति भावः। जातिलक्ष्म इति पदम् नकारान्तनपुंसकलिङ्गस्य जातिलक्ष्मन् इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। जातिचिह्नम् इति भावः। गृहांशादि इति पदम् इकारान्तनपुंसकलिङ्गस्य गृहांशादि इति शब्दस्य प्रथमाविभक्तेः
एकवचनान्तं रूपं। ग्रहाः, अंशाः इत्यादयः। कपालानि इति पदम् अकारान्तनपुंसकलिङ्गस्य कपाल इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं। कपालानि गीतानि इति भावः। कम्बलम् इति पदम् अकारान्तनपुंसकलिङ्गस्य कम्बल इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। कम्बलगीतानि इति भावः। नानाविधाः इति पदम् अकारान्तपुल्लिङ्गस्य नानाविध इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपम्। अनेकप्रकाराः इति भावः। गीतयः इति पदम् इकारान्तस्त्रीलिङ्गस्य गीति इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं। गानानि इति भावः। इति अव्ययम्। एतावान् इति पदम् तकारान्तपुल्लिङ्गस्य एतावत् इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपम्। एतत् परिमाणम् इति भावः। वस्तुसङ्ग्रहः इति पदम् अकारान्तपुल्लिङ्गस्य वस्तुसङ्ग्रह इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं। पदार्थसङ्ग्रहः इति भावः। प्रतिपाद्यते इति क्रियापदम् अस्ति। अत्र प्रति उपसर्गपूर्वकस्य पादि इति ऋजन्तधातोः कर्मणि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं। कथ्यते इति भावः। अधुना सन्धिभागं पठामः। श्रुतयस्तथा इति सन्धियुक्तं पदम् अस्य विच्छेदः अस्ति। श्रुतयः तथा इति अत्र विसर्गसन्धिः विसर्गस्य सकारः च अस्ति। विकृता द्वादश इति सन्धियुक्तं पदम् अस्य विच्छेदः अस्ति। विकृताः द्वादश इति अत्र विसर्गसन्धिः अस्ति। द्वादशाप्यमी अत्र सन्धिद्वयम् अस्ति। पूर्वं सवर्णदीर्घसन्धेः विच्छेदं पश्यामः। द्वादश अपि द्वादशापि अत्र सवर्णदीर्घसन्धिः अस्ति। अधुना यणसन्धेः विच्छेदं पश्यामः। अपि अमि अप्यमि अत्र यणसन्धिः अस्ति। जातयो वर्णाः इति सन्धियुक्तं पदम् अस्य विच्छेदः अस्ति। जातयः वर्णाः इति अत्र विसर्गसन्धिः अस्ति। वर्णाद्वीपानि इति सन्धियुक्तं पदम् अस्य विच्छेदः अस्ति। वर्णाः द्वीपानि इति अत्र विसर्गसन्धिः अस्ति। द्वीपान्यार्षम् इति सन्धियुक्तं पदम् अस्य विच्छेदः अस्ति। द्वीपानि आर्षम् इति अत्र यणसन्धिः अस्ति। विनियोगाश्च इति सन्धियुक्तं पदम् अत्र सन्धिद्वयम् अस्ति। अस्य विच्छेदः अस्ति। विनियोगाः च इति अत्र विसर्गसन्धिः श्चुत्वसन्धिः च अस्ति। ग्रामाश्च इति सन्धियुक्तं पदम् अत्रापि सन्धिद्वयम् अस्ति। अस्य विच्छेदः अस्ति। ग्रामाः च इति अत्र विसर्गसन्धिः श्चुत्वसन्धिः च अस्ति। मूर्छनास्थानाः अत्र विसर्गसन्धिः अस्ति।
विसर्गस्य सकारः च। अस्य विच्छेदः अस्ति मूर्छनाः तानाः इति। कूटाश्च अत्र विसर्गसन्धिः श्चुत्वसन्धिः च अस्ति। अस्य विच्छेदः अस्ति कूटाः च इति। खण्डमेरुश्च अत्र विसर्गसन्धिः श्चुत्वसन्धिः च अस्ति। अस्य विच्छेदः अस्ति खण्डमेरुः च इति। प्रयोगो वर्णलक्षणम् अत्र विसर्गसन्धिः अस्ति। अस्य विच्छेदः अस्ति प्रयोगः वर्णलक्षणम् इति। त्रिषष्टिरप्यलङ्कारास्त्रयोदशविधम् एतत् सन्धियुक्तं पदम्। अत्र बहवः सन्धयः सन्ति। अहम् अत्र विच्छेदं कृत्वा तस्य सन्धेः नाम वदिष्यामि। त्रिषष्टिः अपि त्रिषष्टिरपि अत्र विसर्गसन्धिः। अपि अलङ्काराः अप्यलङ्काराः यणसन्धिः। अलङ्काराः त्रयोदशविधम् अलङ्कारास्त्रयोदशविधम्। अत्र विसर्गसन्धिः विसर्गस्य सकारः च अस्ति। नानाविधा गीतयः अत्र विसर्गसन्धिः अस्ति। अस्य विच्छेदः अस्ति नानाविधाः गीतयः इति। गीतयश्चेत्येतावान् अत्र सन्धिद्वयम् अस्ति। अतः अहं विच्छेदं कृत्वा सन्धिनाम वदिष्यामि। गीतयः च गीतयश्च अत्र विसर्गसन्धिः विसर्गस्य सकारः श्चुत्वसन्धिः च अस्ति। गीतयश्च इति गीतयश्चेति अत्र गुणसन्धिः अस्ति। गीतयश्चेति एतावान् गीतयश्चेत्येतावान् अत्र यणसन्धिः अस्ति। अधुना समासभागं पश्यामः। अत्र प्रथमायां पङ्क्तौ समस्तपदानि सन्ति। द्वितीयायां पङ्क्तौ तेषां विग्रहवाक्यानि सन्ति। तृतीयायां पङ्क्तौ समासनामानि सन्ति। अहं क्रमेण वाचनं करोमि। स्वरगताध्याये स्वरगतः इति अध्यायः स्वरगताध्यायः। तस्मिन् स्वरगताध्याये कर्मधारयः समासः। नादसम्भूतिः नादस्य सम्भूतिः नादसम्भूतिः षष्ठीतत्पुरुषः समासः। काकल्यन्तरयोः काकली च अन्तरं च काकल्यन्तरे तयोः काकल्यन्तरयोः इतरेतरद्वन्द्वः समासः। श्रुतिजातयः श्रुतीनां जातयः श्रुतिजातयः षष्ठीतत्पुरुषः समासः। त्रिषष्टिः त्र्यधिकाषष्टिः त्रिषष्टिः कर्मधारयः समासः। स्वरसाधारणं स्वरेषु साधारणं स्वरसाधारणं सप्तमीतत्पुरुषः समासः। जातिसाधारणं जातिषु साधारणं जातिसाधारणं सप्तमीतत्पुरुषः समासः। वर्णलक्षणं वर्णानां लक्षणं वर्णलक्षणं षष्ठीतत्पुरुषः समासः। त्रयोदशविधं त्र्यधिकादश त्रयोदश कर्मधारयः समासः। त्रयोदशविधाः यस्य तत् त्रयोदशविधं बहुव्रीहिः समासः। जातिलक्ष्म जातीनां लक्ष्म जातिलक्ष्म षष्ठीतत्पुरुषः समासः। वस्तुसङ्ग्रहः वस्तूनां सङ्ग्रहः वस्तुसङ्ग्रहः षष्ठीतत्पुरुषः समासः। अधुना
भावार्थं पठामः। प्रथमे स्वरगताध्याये आदौ नादानाम् उत्पत्तिस्थानं, शरीरं तथैव श्रुतीनाम् उत्पत्तिस्थानम् इत्येतेषु विषयेषु कथ्यते। अनन्तरं सप्तशुद्धाः स्वराः, विकृताः स्वराः, कुलानि, जातयः, वर्णाः, द्वीपानि, ऋषयः, दैवतं, ग्रामाः, छन्दांसि, स्वराणां योग्यं विभाजनम् इत्यादयः विषयाः कथ्यन्ते। पुनश्च श्रुतीनां जातयः, ग्रामाः, मूर्छनाः, शुद्धानां तानानां, कूटानां तानानां च योग्यं विभाजनं, प्रस्तारः, खण्डमेरुः, नष्टोद्दिष्टप्रबोधकः, स्वरसाधारणं जातिसाधारणं च इति एते विषयाः अत्र उच्यन्ते। पुनः अग्रे काकल्यनिषाद अन्तर्निषादयोः उचितः उपयोगः, वर्णलक्षणं, 63 अलङ्काराः, 13 जातयः, ग्रहाः, अंशाः च इत्यादयः विषयाः, तदनन्तरं कपालानि, कम्बलं, गीतानि, विविधाः गीतयः च इत्यादयः विषयाः कथ्यन्ते। मित्राणि, एषः भागः अत्रैव समाप्तः। अग्रिमे भागे वयं पुनः मेलिष्यामः। धन्यवादः।